श्रीमद्भागवतं चतुर्थस्कन्धः अध चतुर्दशोऽध्यायः 27 श्लोकः। एते चान्ये च विभुता प्रभवो वरशापयोगो देके भवन्ति नृपते सर्वदेवमयो नृपक तस्मान् मां कर्मभिर्विभ्रायजत्वं कथमश्चराः बलिं च मह्यं हरत मत्तोऽन्यकोक्रबुग्भुमान् मैत्रेय उवाच इत्थं विभर्गयमतिके पापीयानुत्तपदं कथक अनुनीयमानस्तद्याज्ञानचक्रे पृष्ठमङ्गलग इति ते सत्कृतास्तेन द्विजा पण्डितमानिना भग्नायां भव्ययाज्ञायां तस्मै विदुरशुक्रतुः हन्यतामेष पापप्रकृतिदारुणः जीवज्जगदशावाशो गुरुते भस्मसादृभं नायमरुकत्य सत्वृतो नरदेववराशनं योधि यज्ञपतिं विष्णुं विनिन्द ज्ञनपत्रपक गोवैनं परिचक्षित वेनमेकमृतो शुभं प्राप्त ईदृशमैश्वर्यं यदनुग्रहभाजनक नित्यं व्यवसिता हन्तुं ऋषयोरूढमन्यवक निजग्नोर्हूङ्कुरोदैर्वेनं कथमच्युतनिन्दया ऋषिभिः स्वाश्रमपदं कदे पुत्रकलेवरं शुनीता बालयामास विद्यायोगेन शोचते एकता मुनयस्तेतो सरस्वत् शलिलाब्लुताः हुत्वाग्नि सत्कदा चक्रो रूपविष्टा शरित्तडे वीक्षोति दंस्तदोद्बाधान् आहुर्लोकभयङ्करान् अभ्यभद्रमनाधाय तस्युभ्यो न भवेद्भुवग एवं वृषन्त ऋषयो दावतां सर्वदोतिशं वांशो समुद्दितो पूरे चोराणाम् अभिलुम्बताम् तदुपत्रवमाज्ञाय लोकस्य वशुलुम्बताम् भर्दर्यो भरदे तस्मिन् नन्योन्यं च जिकांशता शूरप्रायं जनपदं हीनसद्वम् अराजकं लोकानावरयञ्जक्ता अभिदत्तोषदर्शिनः ब्राह्मण समदृक्षान्तो दीनानां समुपेक्षकः स्रवते ब्रह्म तस्याभि भिन्नपाण्डोद्भयो यथा नाङ्गस्य वंशो राजर्षे रेष संस्थातुमर्हते अमोघवीर्या किनृपा वंशेऽस्मिन् केशवाश्रयाः विनिचित्यैवं ऋषयो विपन्नस्य महीपतेः ममन्दुरूरुं तरसा तत्रासीत् बाहुको नरक काककृष्णोदी क्रस्वाङ्गो क्रस्वभागुर्महाकणुगो क्रस्वबाणिम्ननाशाग्रो रक्ताक्साम्रमूर्धजग तन्तु देवनतं दीनं किं करोमीति वादिनं निषीदेत्य भ्रुवंस्ताद स निषादस्थोऽभवत् तस्य वंश्यास्तु नैषादा गिरिगाननकोचराः येनाहरज्जामानो वेनकल्मषम् उल्पनम्। इति श्रीमद्भागवतमहापुराणे चतुर्थस्कन्धे भृतुचरित्रे निषादोत्पत्तिर्नाम चतुर्दशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।